ॐ रौद्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभ्रुविजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते यङ्लुक् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ तावत् अस्माभिः बोभू इति यङ्लुङन्तस्य धातोः लुटः आरभ्य लृङ् लकारं यावत् रूपाणि उक्तानि। तत्र लुटि बो भविता इत्यादीनि, लृटि बो भविष्यति इत्यादीनि, लोटि तत्र बो भवीतु बो भूतु बो भूतात् इत्यादीनि। ततः लङि अबो भवीत् अबो भूत् अबो भूताम् अबो भवुः इत्यादीनि। विधिलिङि बो भूयात् बो भूयातां बो भूयास्ताम् इत्यादीनि। विधिलिङि बो भूयात् इत्यादीनि, आशीलिङि बो भूयात् बो भूयास्ताम् इत्यादीनि। ततः लुङि तत्र अबो भूवीत् अबो भूत् अबो भूताम् इत्यादीनि। बहुवचने तत्र अबो भूवुः इति पठितं। लृङि अबो भविष्यत् इत्यादीनि च रूपाणि साधितानि। ततः परं स्पर्धधातुः अस्माभिः पठितुम् आरब्धः। तस्य पास्पर्धीति पास्पर्धि पास्पर्धः पास्पर्धति पास्पर्त्सि इत्यादीनि लटि रूपाणि साधितानि। ततः लिटि पास्पर्धाञ्चकार इत्यादीनि, लुटि पास्पर्धिता, लृटि पास्पर्धिष्यति, लोटि पास्पर्धीतु पास्पर्धु, अत्र लोटि रूपाणि साधनीयानि सन्ति। लोटि अत्र अस्माभिः नैव लोटि अपि साधितानि खलु, सत्यं सत्यं। लङि अपि रूपाणि साधितानि, तत्र अपास्पर्धीत् इत्यादीनि। एवं खलु। विधिलिङि रूपाणि वक्तव्यानि सन्ति अग्रे। अत्र प्रक्रियाणां स्मारणं ग्रन्थकारेण क्रियमाणं वर्तते इति कृत्वा तत्र विचारः नाम पूर्वं पठिताः एव सन्ति। तानि सूत्राणि अस्माभिः यद्यपि पूर्वं पठितानि एव वर्तन्ते, तथापि तत्र तेषां स्मरणपूर्वकं पुनः अत्र गणे क्षन्तव्यः यङ्लुक् प्रकरणे प्रवर्तनम् इति कश्चन महान् विषयः भवितुमर्हति। यतोहि तत्र षड्लिङ्गप्रकरणे क्षन्तव्यः दशगणीप्रकरणे यावदस्माभिः पठितं वर्तते तस्य सर्वस्यापि पठनं कृत्वा पुनः अत्र कथनं नाम विशेषः तु भवत्येव। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अपास्पर्त इति अपास्पर्धत् इति स्थिते हल्ङ्यादिना तकारलोपे वावसाने इति
चर्तुविकल्पिति भावः। अपास्पर्धाम् अपास्पर्धुः सिपितु अपास्पर्धस् इति स्थिते जष्ट्वे दश्च इति दकारस्य ऋत्वपक्षे अपास्पर्ऋस् इति स्थिते हर्न्यादिना सकारलोपे रोरि इति रेफलोपे ढ्रलोपे इति दीर्घे विसर्गे अपास्पाः इति रूपं। न च दीर्घे दश्च इति ऋत्वम् असिद्धमिति शङ्क्यं। ढ्रलोपे इति सूत्रे ढ्रग्रहणेन लणसूत्रे जरगृधेः अजर्घाः इति भाष्यप्रयोगेण च पूर्वत्रासिद्धीयम् इत्यस्य अप्रवृत्तिबोधनात् अपास्पर्धम् अपास्पर्ध्व अपास्पर्ध्म इति इमानि रूपाणि अस्माभिः एतावत् पर्यन्तः व्याख्यायाः भागः अस्माभिः गते पाठे पठितः। इदानीं मूले तु तावत् तत्र स्पर्धधातोः विशेषः उक्तः सर्वोऽपि, नाम मुख्यानि रूपाणि उक्तानि। विधिलिङ्गः आरभ्य रूपाणि अस्माभिः अग्रे तु वक्तव्यानि सन्ति एव। एतावान् विशेषः गते पाठे प्रवृत्तः। अयम् अस्मत्क्रमे तृतीयः पाठः अस्य यङ्लुक् प्रकरणस्य प्रवृत्तोऽभूत्। अधुना तावत् अस्मत्क्रमे यङ्लुक् प्रकरणस्यास्य चतुर्थः पाठः आरब्धो भवति। तत्र व्याख्याता कथयति लिङि पास्पर्ध्यात् पास्पर्ध्याताम् पास्पर्ध्यास्ताम् इत्यादि। नाम पास्पर्ध्यात् इति तु विधिलिङि अपि च आशीर्लिङि समानं भवति प्रथमपुरुषस्य एकवचने। वयमादौ विधिलिङि एव वदिष्यामः, ततः व्याख्यात्रा तत्र पास्पर्ध्यास्ताम् इति आशीर्लिङ्गः अपि रूपं दत्तमस्ति, तद् वयम् अग्रे वदिष्यामः। आदौ विधिलिङि वदामः, तदनन्तरम् आशीर्लिङि वदामः। विधिलिङि पास्पर्ध्यात् पास्पर्ध्यातां पास्पर्ध्युः पास्पर्ध्याः पास्पर्ध्यातं पास्पर्ध्याता पास्पर्ध्यां पास्पर्ध्याव पास्पर्ध्याम। आशीर्लिङि तत्र पास्पर्ध्यात् पास्पर्ध्यास्तां पास्पर्ध्यासुः पास्पर्ध्याः पास्पर्ध्यास्तं पास्पर्ध्यास्ता पास्पर्ध्यासं पास्पर्ध्यास्व पास्पर्ध्यास्म। ततः लुङि अग्रे कथयति। लुङि अपास्पर्धस् इति स्थिते अस्ति स्योपृक्तेति नित्यम् ईट् अपास्पर्धस्। तत्र अपास्पर्धस् इति कुतः? त इति स्यात् खलु। तत्र अपास्पर्धीत् इति रूपं साधनीयं वर्तते। तर्हि अपास्पर्धस् त इत्यपि वक्तव्यं वा इति। अस्तु पश्यामः। अस्ति चोपृक्तेति नित्यम् ईट् एवं खलु। इटः ईटि इति नाम सिज् लुक् भवति इति भावः। सलोपः इटः ईटि परतः सिचः लुक् इति खलु। इटः ईटि इति सलोपः नाम तत्र इट् ईटि इत्यनेन सलोपः भवति इति भावः। वा न वा? कः? सिज्रूपस्य लोपः इति भावः। अपास्पर्धीत्। अतः व्याख्याता वस्तुतः अस्यां पङ्क्तौ लुङि अपास्पर्धसत् इति वक्तव्यम् इति अहं चिन्तयामि। सम्यक्। ततः ईडागमः, ततः सलोपः, ततः अपास्पर्धीत् इति सिद्ध्यति। कथयति अपास्पर्धीत् अपास्पर्धिष्टाम् अपास्पर्धिषुः एवं खलु। तत्र मध्यमपुरुषे अपास्पर्धिष्टाम् नैव अपास्पर्धिष्व प्रथमपुरुषे कथम्? अपास्पर्धीत् अपास्पर्धिष्टाम् अपास्पर्धिषुः। मध्यमपुरुषे अपास्पर्धीः अपास्पर्धिष्टम् अपास्पर्धिष्टा अपास्पर्धिषम् अपास्पर्धिष्व अपास्पर्धिष्म।
इति इमानि लुङि लकार रूपाणि भवन्ति। समीचीनं। ततः लृङि अपास्पर्धिष्यत् अपास्पर्धिष्यताम् अपास्पर्धिष्यन् अपास्पर्धिष्यः अपास्पर्धिष्यतम् अपास्पर्धिष्यत अपास्पर्धिष्यम् अपास्पर्धिष्याव अपास्पर्धिष्याम इति च लृङि रूपाणि अत्र भवन्ति। इति स्पर्धधातोः रूपेषु अत्र विशेषः उक्तः। यद्यपि अत्र नूतनं सूत्रं तथा किमपि न पठितं, परन्तु एतावता अस्माभिः दशगण्यां या व्यवस्था पठिता वर्तते तां व्यवस्थां पुरस्कृत्य एव अत्र रूपाणां साधनं कर्तव्यं भवेत्। यङ्लुक् प्रकरणे सूत्राणि अत्यल्पानि सन्ति, नूतनानि सूत्राणि अत्यल्पानि सन्ति। पुरातनप्रक्रिया अस्माभिः अत्र स्मर्तव्या भवति। नाम दशगण्यां या प्रक्रिया पठिता, यानि सूत्राणि पठितानि तेषाम् अत्र महती काचिद् अपेक्षा भवति। इदानीम् अग्रे गाधृधातुः स्वीक्रियमाणः वर्तते। अयं गाधृधातुः यः वर्तते विलोडनार्थे भवति खलु, पूर्वं पठितं खलु, गाधृप्रतिष्ठालिप्सयोर्ग्रन्थे च इति पठितं खलु। विलोडनार्थे नाम प्रतिष्ठालिप्सयोर्ग्रन्थे च। तत्र किमर्थं पूर्वं विशेषेण भू अपि च स्पर्धधातुः पठितः इति चेत् एतद्धातुद्वयं पुरस्कृत्य प्रायशः यङ्लुक् प्रकरणे प्रधानरूपेण या प्रक्रियायाः अनुवर्तनं भविष्यति सा प्रक्रिया सर्वापि अत्र उक्ता अभूत्। क्वचित् नावीन्यं भविष्यति, नूतनानि सूत्राणि आगमिष्यन्ति। केचन अन्यनियमाः अपि पूर्वं पठिताः मध्ये अपेक्षिताः भवेयुः, परन्तु सामान्येन सर्वत्र एतादृशी प्रक्रिया तु भविष्यत्येव। अग्रे गच्छति। गाधृधातोः यङ्लुवन्तात् लटस्तिपि ईट् पक्षे जागाधीति इति सिद्धवत् कृत्य ईडभावपक्षे आहा, एवं खलु। गाधृ इति भवति, ऋवर्णस्य इति संज्ञा भवति। ऋदित्वं तु, ऋदित्करणं तु अस्माभिः पूर्वं नागलोकशास्त्रऋजुताम् इत्यादिषु पठितमेव। अस्तु, तर्हि गाधः गाधः गागाधः जगाध दीर्घोकितः जागाध य यङः लुक् भवति खलु, एवं तत्तु पूर्वमेव जायते सर्वं। जागाध इति यङ्लुक् धातुः अत्र सम्पद्यते। अतः तिप्रत्यये सति ईडागमः भवति चेत् जागाधीति इति प्रयोगः भवति, परन्तु मूले सः प्रयोगः न दत्तः वर्तते। ईडभावपक्षीयः प्रयोगः तत्र ग्रन्थकारेण मूले प्रदत्तः वर्तते। तत्रैव कथयति, व्याख्याता कथयति, जागाधत्ति इति स्थिते झषस्ततोर्धोधः इति तकारस्य धः जागाधद्धि इति जायते। ततः झराञ्झषि इत्यनेन पूर्व तत्र धकारस्य दकारे सति अर्थात् जष्ठे सति जागाद्धः नैव जागाद्धि इति लटः प्रथमपुरुषस्य एकवचने रूपम् अत्र जायते। ततः द्विवचने कथयति जागाद्धः, तस् प्रत्ययः भवति, बहुवचने जागाधति अदभ्यस्तात्। समीचीनम्। अग्रे कथयति व्याख्याता, सिपि ईट् पक्षे जागाधीषि इति सिद्धवत् कृत्य ईडभावपक्षे आह जागात्सि इति, एवं खलु। तर्हि अत्र तदेव प्रक्रियां दर्शयति व्याख्याता। जागाधसि इति स्थिते एकाचो बशो भर्जन्तस्य द्वोः इति गस्य भष् भावः भवति, एवं खलु। तर्हि जागा लक्ष्यम् अस्ति,
जाघात्सि इति बष्भावेन गकारस्य स्थाने घकारः आगच्छति। एवं खलु? तर्हि जाघाधसि इति आगतम्। अग्रे कथयति धस्य चर्त्वं जाघात्सि जाघात्सि इति सिद्धं भवति। एवं खलु? ततः आम् अग्रे द्विवचने जागाद्धः, बहुवचने जागाद्ध नाम मध्यमपुरुषस्य बहुवचने जागाद्धः इति। ततः उत्तमपुरुषस्य एकवचने जागाध्मि, द्विवचने जागाध्वः जागाध्मः। लिटः एकं रूपं कथयति जागाधाञ्चकार। अत्र सर्वाणि रूपाणि वदामः। जागाधाञ्चकार जागाधाञ्चक्रतुः जागाधाञ्चक्रुः जागाधान् चकर्थ जागाधान् चक्रतुः जागाधान् चक्र जागाधान् चकार जागाधान् चक्र जागाधान् चक्रिव जागाधान् चक्रिम। लुटि जागाधिता जागाधितारौ जागाधितारः जागाधितासि जागाधितास्थः जागाधितास्थः जागाधितास्मि जागाधितास्वः जागाधितास्मः। एवं खलु? ततः लृटि एकं रूपं दत्तं जागाधिष्यति जागाधिष्यति जागाधिष्यतः जागाधिष्यन्ति जागाधिष्यसि जागाधिष्यथः जागाधिष्यथः जागाधिष्यामि जागाधिष्यावः जागाधिष्यामः। लोटि जागाधीतु मूलयमानानि न दत्तानि सन्ति, व्याख्यात्र उच्यमानानि सन्ति। एवं खलु? आम् जागाधीतु जागाद्धु जागाद्धात् इति त्रीणि रूपाणि प्रथमपुरुषस्य एकवचने भवन्ति। ईटः पक्षे ईडभावपक्षे तातङ्गः पक्षे च। द्विवचने जागाद्धां, बहुवचने जागाधतु। मध्यमपुरुषस्य एकवचने रूपद्वयं जागाद्धि जागाद्धात्। एवं खलु? द्विवचने जागाद्धं, बहुवचने जागाद्ध। ततः लोटि उत्तमपुरुषे जागाधानि जागाधाव जागाधाम इति इमानि रूपाणि भवन्ति। ततः अग्रे लङ्लकारः भवति। तस्य इटः पक्षे अजागाधीत् इति रूपं भवति। ईडभावपक्षस्य न ईटः पक्षे अजागाधीत् ईडभावपक्षे अजाघात् इति प्रदत्तमस्ति मूले। द्विवचने अजागाद्धम् इति व्याख्याता कथयति, बहुवचने अजागाधुः इति बहुवचने। एवं खलु? अग्रे कथयति सिपि ईट् पक्षे अजागाधीः इति सिद्धवत् कृत्य आह ईडभावपक्षे सिद्धवत् कृत्य ईडभावपक्षे आह सिपि नाम लङि अस्ति लङि अजागाधीः अजागाधीत् अजागाधीः इति एकं तदभावपक्षे सिपि इति मूले उक्तं खलु किं सिपि ऋत्वपक्षे अजाघाः कथयति अजागाध स इति स्थिते भष् भावे जष्ट्वे। एवं खलु? दश्च इति दस्य ऋत्वपक्षे एकक्षणम् अजागाध स इति स्थिते भष् भावे किं जातम् अजाघाध स जष्ट्वे अजाघाद स। एवं खलु? दश्च इति तस्य ऋत्वपक्षे अजागार स जष्टुं जलां जष्टसि इति खलु? अजाघार स हल्ङ्यादिलोपे अजाघार रेफस्य विसर्गे अजाघाः इति रूपमित्यर्थः। समीचीनं। पक्षे अजाघाद इति बोध्यं नाम यत्र ऋत्वं न भवति तस्मिन् पक्षे
अजाघाद् इति भवति। एवं खलु? तर्हि सिपि इमानि रूपाणि भवन्ति। एवं लङि सिपि। अजागाद्धाम् इति द्विवचने एवं खलु? सिपि एव खलु एषः विचारः क्रियमाणः अस्ति। तर्हि अजागाद्धाम् इत्यादि नाम अजागाद्धाम् इति तु रूपं द्विवचने भवेत्, परन्तु इदं प्रथमपुरुषस्य द्विवचने भवति, अतः अत्र अजागाद्धम् इति वक्तव्यम् इति मम भाति। एवं खलु? इत्यादि नाम बहुवचने अजागाद्ध, उत्तमपुरुषे अजागाधम्, अजागाध्व, अजागाध्म एवं रूपाणि भवन्ति। विधिलिङ्गः आशीर्लिङ्गः च परतया जागाध्यात् इति एकविधमेव रूपं दत्तमस्ति। रूपाणि वदामः, आदौ विधिलिङ्गे वदामः। जागाध्यात्, जागाध्यातां, जागाध्यौः, जागाध्याः, जागाध्यातं, जागाध्यात, जागाध्यां, जागाध्याव, जागाध्याम। आशीर्लिङ्गे जागाध्यात्, जागाध्यास्तां, जागाध्यासुः, जागाध्याः, जागाध्यासं, जागाध्यास्तं, जागाध्यास्ता, जागाध्यासं, जागाध्यास्व, जागाध्यास्म इमानि रूपाणि भवन्ति। लुङि कथयति अस्ति से जो प्रकृति नित्य में ईट अजागाधीत, अजागाधिष्ठाम इत्यादि रूपाणि वदामः। अजागाधीत, अजागाधिष्ठाम, अजागाधिषुः, अजागाधीः, अजागाधिष्ठम्, अजागाधिष्ठा, अजागाधिषम्, अजागाधिष्व, अजागाधिष्म एवं खलु? ततः लृङि अजागाधिष्यत्, अजागाधिष्यताम्, अजागाधिष्यन्, अजागाधिष्यः, अजागाधिष्यतम्, अजागाधिष्यत, अजागाधिष्यम्, अजागाधिष्याव, अजागाधिष्याम इमानि रूपाणि भवन्ति। अग्रे नाथृधातुः स्वीक्रियते, बहुवादिकः। नाथृयाच्ञोपदावैश्वर्याशीषु इति पठितः खलु धातुः। तत्र कथयति नाथृ इति उदाहरणसूचनं। मूले नाथृ इति उक्तवान् खलु, नाम नाथृधातोः यङ्लुमन्तानि रूपाणि कथयामः इति। वर्गद्वितीयान्तो यन् धातुः न झषन्तः नाम थकारान्तः वर्तते इति भावः। थकारश्च झष् प्रत्याहारे नान्तर्भवति। कथयति तस्य ईट् पक्षे नानाथीति, नानाथ् इति भवति खलु यङ्लुमन्तः, नानाथीति इति सिद्धवतकृत्य ईडभावपक्षे आह नानातीति, मूले नानाति प्रथमपुरुषस्य एकवचने एव नानाथ ति इति स्थिते खरि चेति तस्य चर्त्वं झषस्तथोर्धोधः इति एकाचो वशोवश्झषन्तस्य इति च न अझषन्तत्वात् तन्न भवति इति भावः। द्विवचने कथयति नानात्तः, नानाथति इति बहुवचने च कथयति व्याख्याता। नानात्तः इति मूले अपि रूपं प्रदत्तम् अस्ति एव। मध्यमपुरुषस्य रूपाणि कथयति नानाथीति, नानात्सि इति एकवचने, द्विवचने नानात्थः, बहुवचने नानात्थः। एवमेव ईटः विकल्पपक्षात् उत्तमपुरुषस्य एकवचने अपि रूपद्वयं नानाथीमि, नानात्मि, नानात्वः, नानात्मः। मध्ये लिटं, लुटं, लृटं च त्यक्तवान् लोटः रूपाणि कथयन् अस्ति, परन्तु वयं तु क्रमशः रूपाणि वदामः। ततः लटः अनन्तरं लिट् भवति, तस्य क्रियः नाम आमन्तात् क्रियः अनुप्रयोगे नानाथान् चकार, नानाथान् चक्रतुः, नानाथान् चक्रुः, नानाथान् चकर्थ, नानाथान् चक्रतुः, नानाथान् चक्र, नानाथान् चकार, नानाथान्
चकर नानाथान् चकृव नानाथान् चकृम भुविलिटि नानाथां बभूव नानाथां बभूवतुः नानाथां बभूवुः नानाथां बभूविथ नानाथां बभूवथुः नानाथां बभूव नानाथां बभूव नानाथां बभूविव नानाथां बभूविम असिलिटि नानाथामासा नानाथामासतुः नानाथामासुः नानाथामासिथ नानाथामासत्थुः नानाथामासा नानाथामासा नानाथामासिव नानाथामासिम लुटि नानाथिता नानाथितारो नानाथितारः नानाथितासि नानाथितास्थः नानाथितास्था नानाथितास्मि नानाथितास्वः नानाथितास्मः लृटि नानाथिष्यति नानाथिष्यतः नानाथिष्यन्ति नानाथिष्यसि नानाथिष्यथः नानाथिष्यथा नानाथिष्यामि नानाथिष्यावः नानाथिष्यामः लोटि कथयति नानाथीतु नानात्तु नाम ईट् विकल्पं पुरस्कृत्य ईड् विकल्पं पुरस्कृत्य रूपद्वयम् अपि च तातङः पक्षे अपि भविष्यति खलु नानातात् नानाथीतु नानात्तु नानातात् द्विवचने नानात्तं बहुवचने नानात्थतु एवं खलु मध्यमपुरुषस्य एकवचने कथयति व्याख्यातः हेर्धि तस्य जष्ट्वेन दः नानाद्धि एवं खलु तातङः पक्षे नानात्तात् ईट् तु अत्र न भवति यतोहि हे अपित्वं भवति यमो वा इत्येतस्य कृते तु पित्परकत्वमेव अपेक्षितम् इत्यपि अवधानं कर्तव्यम् नानाद्धि नानात्तात् द्विवचने नानात्तं बहुवचने नानात्ता उत्तमपुरुषस्य रूपाणि कथयति व्याख्याता नानाथानि नानाथाव नानाथाम इति लोटि मूले तु इतः परं रूपाणि नोक्तानि नाम पूर्वदेव सर्वाणि रूपाणि भविष्यन्ति इति कृत्वा नोक्तानि व्याख्याता कथयन्नस्ति सौकर्यार्थं लङि कथयति लङि अनानाथीत् अनानात् एवं खलु ईटः विकल्पद्वारा अनानात्ताम् अनानथुः इति प्रथमपुरुषः इत्यादि नाम अन्यानि अपि रूपाणि अत्र ज्ञेयं मध्यमपुरुषे अनानाथीः अनानात् इति एकवचने अनानात्तम् इति द्विवचने अनानात्त इति बहुवचने उत्तमपुरुषस्य रूपाणि अनानाथम् अनानात्व अनानात्म इत्यादीनि भवन्ति एवं खलु विधिलिङि व्याख्यातरानोक्तानि वयं वदामः नानाथ्यात् नानाथ्यास्तां नानाथ्यात् नानाथ्यातां नानाथ्युः नानाथ्याः नानाथ्यातं नानाथ्यात नानाथ्यां नानाथ्याव नानाथ्याम आश्रिलिङि नानाथ्यात् नानाथ्यास्तां नानाथ्यासुः नानाथ्याः नानाथ्यास्तं नानाथ्यास्त नानाथ्यासं नानाथ्यास्व नानाथ्यास्म लुङि कथयति व्याख्यातः अस्ति सिजोपृक्ते इति नित्यम् ईट् इति एवं खलु अनानाथीत् अनानाथिष्टाम् इत्यादि अनानाथिषुः मध्यमपुरुषे अनानाथीः अनानाथिष्टम् अनानाथिष्ट अनानाथिषम् अनानाथिष्व अनानाथिष्म लृङि तत्र अनानाथिष्यता नैव अनानाथिष्यत् अनानाथिष्यताम् अनानाथिष्यन् अनानाथिष्यः अनानाथिष्यतम् अनानाथिष्यता अनानाथिष्यम् अनानाथिष्याव अनानाथिष्याम इति इमानि रूपाणि भवन्ति दधेति मूले दधेति कथयति उदाहरणसूचनमिदं नाम उदाहरणं सूच्यमानं वर्तते इति भावः कथयति दधधातोर्लटः तिपि ईट् पक्षे नाम दधधातोः कीदृशात् दधधातोः यङ्लुवन्तात् इति भावः इत्यपि द्रष्टव्यम् ईट् पक्षे दादधीति दध यङ्लुक् दध दीर्घोकितः दादध इति दादधीति दादधीति धारणार्थकः यन् धातुः पूर्वं पठितः खलु यदि दादधीति इति सिद्धवत्कृत्या ईडभावपक्षे आह दादधीति एवं खलु
दादद्धि इति। तत्र दादधति इति स्थिते झषस्ततोर्धोधः इति तकारस्य धकारः। एवं खलु। तदनन्तरं पूर्वधकारस्य जष्ट्वेन दकारः भवति, दादद्धि इति जायते इति पक्षे रूपं भवति। द्विवचने दादद्धः इति रूपं दत्तमस्ति, बहुवचने दादधति इति भविष्यति। व्याख्याता कथयति दादधीषीति इति सिद्धवत्कृत्याः, नाम ईडागमपक्षे सिद्धवत्कृत्याः दाधत्सि मध्यमपुरुषस्य एकवचने लटि कथयति एकाचो वशो वश झषन्तस्य स्थोः इति दस्य भष धस्य खरिच इति चर्त्स्वम् इति भावः। दाधत्सि द्विवचने दाधत्थः इति कथयति, दादत्थः इति कथयति, बहुवचने दादत्थ इति मध्यमपुरुषः। उत्तमपुरुषस्य दादध्मि इत्यादि इति कथयति, नाम एकमेव रूपं ददाति, अन्यानि रूपाणि कथयामि। दादध्मि दादध्मि दादध्वः दादध्मः इति इमानि रूपाणि भवन्ति। अग्रे लोटः विषये एव चर्चां कुर्वन्नस्ति। मूले तु अग्रे लङादिषु चर्चा क्रियमाणा अस्ति। अस्तु, लोटः पूर्वं लिडादीनामपि रूपाणि वदामः। तत्र लटि, तत्रापि क्रीन्, क्षन्तव्यं लिटि, तत्रापि क्रीलिटि, दादधाञ्चकार, दादधाञ्चक्रतुः, एवं दादधाञ्चकार, दादधाञ्चक्रतुः, दादधाञ्चक्रुः, दादधाञ्चकर्थ, दादधाञ्चक्रतुः, दादधाञ्चक्र, दादधाञ्चकार, दादधाञ्चकर, दादधाञ्चकृव, दादधाञ्चकृम। भुविलिटि दादधां बभूव, दादधां बभूवतुः, दादधां बभूवुः, दादधां बभूविथ, दादधां बभूवथुः, दादधां बभूव, दादधां बभूव, दादधां बभूविव, दादधां बभूविम। असिलिटि दादधामास, दादधामासतुः, दादधामासुः, दादधामासिथ, दादधामासथुः, दादधामास, दादधामास, दादधामासिव, दादधामासिम। लुटि दादधिता, दादधितारौ, दादधितारः, दादधितासि, दादधितास्थः, दादधितास्थ, दादधितास्मि, दादधितास्वः, दादधितास्मः। लृटि दादधिष्यति, दादधिष्यतः, दादधिष्यन्ति, दादधिष्यसि, दादधिष्यथः, दादधिष्यथः, दादधिष्यामि, दादधिष्यावः, दादधिष्यामः। तत्र लोटि कथयति दादधीतु, व्याख्याता कथयति दादधीतु दादद्धु, तातङः पक्षे अपि अवगन्तव्यं। दादद्धां सम्यक् झषोस्तोर्धोधः इति ईडभावपक्षे द्रष्टव्यम्। मध्यमपुरुषस्य एकवचनस्य रूपं कथयति दादद्धि पक्षे, तातङः पक्षे दादद्धात्, द्विवचने दादद्धं, बहुवचने दादद्ध, उत्तमपुरुषस्य एकवचने दादधानि इति दत्तमस्ति। द्विवचने दादधाव, बहुवचने दादधाम, इमानि रूपाणि भवन्ति। ततः लङि कथयति लङस्तिपि ईटि अदाधीति इति सिद्धवत्कृत्य ईडभावपक्षे अदाधत् इति कथयति। मूले पश्यन्तु, अदाधत् एवं खलु। कथयति अदादधत् इति स्थिते हल्यादिना भष्भावे, हल्यादिलोपे भष्भावे धस्य वावसाने इति चर्तुविकल्पे इति भावः। अदाधत् अदाधद् इति रूपद्वयं भवति इति भावः। एवं खलु। द्विवचने अदाद्धां, बहुवचने अदादद्धुः मूले प्रदत्तं वर्तते। एवं खलु। अग्रे तत्र अदाद्धः इति एकं रूपं दत्तमस्ति, पक्षे अदाद्धत् इत्यपि सिपि उच्यमानं वर्तते। कथयति सिपि ईटि अदादधीः इति सिद्धवत्कृत्य ईडभावपक्षे आह, नाम अदादधीः इति ईडयुक्तं रूपमपि अत्र भवत्येव। ईडभावपक्षे उच्यमानमस्ति। अदाधः मूले अस्ति खलु, अदाधः
कथयति अदाधस् स् इति स्थिते जष्ट्वे दश्च इति दस्य रुत्वे एवं खलु हल्ङ्यानसलोपे का स्थितिः अपि स्थितिः कथमस्ति अदाधस् स इति जष्ट्वे अदा दद् स इति जातं दश्च इति दस्य रुत्वे अदा दद् ऋ स् अदा दद् ऋ अदा दद् ऋ इति स्थितिः जाता अदा दर्स् इति क्षन्तव्यः अदा दर्स् इति स्थितिः जाता दस्य रुत्वं कृत्वा हल्ङ्यादिनलोपे अदा दर् रुत्वजष्ट्वयोः सिद्धत्वेन झषन्तत्वात् दस्य भषिति भावः अतः अदाधत् अदाधत् इति एवम् अदाधः इति रूपं भवति इति भावः किं कथयति दत्वरुत्वयोः सिद्धत्वेन सम्यक् अदाधः इति रूपं भवति खलु इति रुत्वपक्षे भवति तदभावपक्षे तु अदाधत् इत्येव भवति इति भावः अतः तद्दत्तमेव अस्ति खलु तद्विकल्पेन चर्तुम् अवगन्तव्यं तदेव अदाधत् इति पक्षे रूपम् इति व्याख्यात्रा स्पष्टतया उक्तमेव खलु अतः अग्रे तत्र कथयति अस्ति सिचो वृत्ते नाम एतावता लङि साधितं खलु अस्ति सिचो वृत्ते इति चेत् लुङः एव विशेषः भवति अतः तत्र विधिलिङ्गिरूपाणि वदामः एवं खलु तत्र विधिलिङ्गि दादध्यात् दादध्यातां दादध्युः दादध्याः दादध्यातं दादध्यात दादध्यां दादध्याव दादध्याम ततः आशीर्लिङ्गि दादध्यात् दादध्यास्तां दादध्यासुः दादध्याः दादध्यास्तं दादध्यास्ता दादध्यासं दादध्यास्व दादध्यास्म सम्यक् लुङि कथयन् अस्ति अस्ति जो वृत्ते इति नित्यम् ईट् इति मत्वा आह अदादधीत् मूले कथयति खलु लुङि दाधीत् अदादाधीत् इति अदादाधीत् अदादधीत् कोऽभिप्रायः नाम प्रायः अतो हलादेर्लघोः इति द्विविधानि रूपाणि भविष्यन्ति अदादाधीत् वृद्ध्यभावपक्षे अदादधीत् अतः अतो हलादेर्लघोः इति स्मारितमस्ति इति कथयति अदादधिष्टाम् इत्यादि अस्तु आदौ वयं वृद्धिपक्षरूपाणि वदामः अदादाधीत् अदादाधिष्टाम् अदादाधिषुः अदादाधीः अदादाधिष्टम् अदादाधिष्ट अदादाधिषम् अदादाधिष्व अदादाधिष्म वृद्ध्यभावे अदादधीत् अदादधिष्टाम् अदादधिषुः अदादधीः अदादधिष्टम् अदादधिष्टा अदादधिषम् अदादधिष्व अदादधिष्म इति इमानि रूपाणि भवन्ति लृङ् अवशिष्टः तत्र वदामः अदादधिष्यत् अदादधिष्यताम् अदादधिष्यन् अदादधिष्यः अदादधिष्यतम् अदादधिष्यत अदादधिष्यम् अदादधिष्याव अदादधिष्याम इति इमानि अत्र रूपाणि भवन्ति येन अग्रे स्कुदि आप्रवणेति धातुः पूर्वं पठितः तद्धातुविषये कथयति स्कुदि आप्रवणे इति त्वान्नुं स्कुन्दि इति जायते खलु कथयति अस्मान् यङ्लुकि उदाहरति चोस्कुन्दीति मूले चोस्कुन्दीति चोस्कुन्ति कथयति ईटि रूपं नाम ईडपक्षे कथं स्कुन्द यङ् यङ्लुक् स्कुन्द यङ् कु स्कुन्द यङ् हरादिशेषः चु स्कुन्द यङ् गुणो यङ्लुकोः चोस्कुन्द यङ् क्षन्तव्य यङ् तु लुप्तः चोस्कुन्द इति धातुः भवति तिपि ईटि च चोस्कुन्दीति इति रूपं भवति एवं खलु कथयति तदभावे त्वाः चोस्कुन्तीति एवं खलु कथयति झरोझरिसवर्णेति दकारस्य नाम चोस्कुन्द ति इति भवति खलु झरोझरिसवर्णेति दकारस्य लोपविकल्पः
चोस्कुन्ति। तर्हि पक्षे आम् नाम कथं स्थितिः जायते, दकारस्य लोपविकल्पः खलु, तर्हि चोस्कुन्द् तिप् झरोझरिसवर्ण इत्यनेन लोपपक्षे चोस्कुन्ति, लोपः यस्मिन् पक्षे न भवति तत्र तकारद्वयस्य श्रवणं भवति, चोस्कुन्ति इति भावः। एवं खलु, कथयति इह यङो लुप्तत्वात्, इह यङो लुप्तत्वादिदित्वाच्च, यङो लुप्तत्वाद् इदित्वाच्च यङन्तिकञ्चाश्रित्य न लोपो न। अग्रे साक्षात् लङि एव रूपाणि उच्यमानानि सन्ति, वयम् अन्यानि अपि रूपाणि वदामः। लटि प्रथमपुरुषस्य द्विवचने चोस्कुन्तः, बहुवचने चोस्कुन्दति, मध्यमपुरुषे चोस्कुन्दीषि इति ईटः पक्षे, ईडभावपक्षे चोस्कुंसि, द्विवचने चोस्कुन्थः, बहुवचने चोस्कुन्थः, उत्तमपुरुषस्य चोस्कुन्दीमि चोस्कुन्द्मि इति एकवचने, चोस्कुन्द्वः चोस्कुन्द्मः। लिटि तत्र चोस्कुन्दाञ्चकार, चोस्कुन्दाञ्चक्रतुः, चोस्कुन्दाञ्चक्रुः, चोस्कुन्दाञ्चकर्थ, चोस्कुन्दाञ्चक्रतुः, चोस्कुन्दाञ्चक्र, चोस्कुन्दाञ्चकार, चोस्कुन्दाञ्चकर, चोस्कुन्दाञ्चकृव, चोस्कुन्दाञ्चकृम। भुवि लिटि चोस्कुन्दां बभूव, चोस्कुन्दां बभूवतुः, चोस्कुन्दां बभूवुः, चोस्कुन्दां बभूविथ, चोस्कुन्दां बभूवत्थुः, चोस्कुन्दां बभूव, चोस्कुन्दां बभूव, चोस्कुन्दां बभूविव, चोस्कुन्दां बभूविम। असि लिटि चोस्कुन्दामास, चोस्कुन्दामासतुः, चोस्कुन्दामासुः, चोस्कुन्दामासिथ, चोस्कुन्दामासथुः, चोस्कुन्दामास, चोस्कुन्दामासिव, चोस्कुन्दामासिम। लुटि चोस्कुन्दिता, चोस्कुन्दितारौ, चोस्कुन्दितारः, चोस्कुन्दितासि, चोस्कुन्दितास्थः, चोस्कुन्दितास्थः, चोस्कुन्दितास्मि, चोस्कुन्दितास्वः, चोस्कुन्दितास्मः। लृटि चोस्कुन्दिष्यति, चोस्कुन्दिष्येते, चोस्कुन्दिष्यन्ते, चोस्कुन्दिष्यति, चोस्कुन्दिष्यतः, चोस्कुन्दिष्यन्ति, चोस्कुन्दिष्यसि, चोस्कुन्दिष्यसि, चोस्कुन्दिष्यथः, चोस्कुन्दिष्यथ, चोस्कुन्दिष्यामि, चोस्कुन्दिष्यावः, चोस्कुन्दिष्यामः। लोटि चोस्कुन्दीतु, चोस्कुन्तु, चोस्कुन्तात्। सम्यक्, त्रीणि रूपाणि। द्विवचने चोस्कुन्तां, बहुवचने चोस्कुन्दतु, मध्यमपुरुषे चोस्कुन्धि, चोस्कुन्दात्, तातङः पक्षे, चोस्कुन्तात् तातङः पक्षे, द्विवचने चोस्कुन्तं, बहुवचने चोस्कुन्त, उत्तमपुरुषे चोस्कुन्दानि, चोस्कुन्दाव, चोस्कुन्दाम। ततः लङि व्याख्यातगति लङि ईडपक्षे अचोस्कुन्दीत् इति सिद्धवत् कृत्य ईडभावपक्षे आह अचोस्कुन् इति मूले उक्तमस्ति खलु, अचोस्कुन् इति कथयति अचोस्कुन्दत् इति स्थिते हल्ङ्यादिन तकारलोपे दकारस्य संयोगान्तलोपः एवं खलु, अतः अचोस्कुन् इत्येव अवशिष्यते इति भावः। एकवचने, द्विवचने अचोस्कुन्ताम् इति दत्तमस्ति मूले, बहुवचने अचोस्कुन्दुः इति च दत्तमस्ति। मध्यमपुरुषस्य एकवचने अचोस्कुन्दीः, अचोस्कुन्, पूर्वदेव हल्ङ्यादिलोपः, संयोगान्तलोपः इत्यादिकं च द्रष्टव्यम्। ततः द्विवचने, मध्यमपुरुषस्य द्विवचने अचोस्कुन्तं, बहुवचने अचोस्कुन्त, उत्तमपुरुषस्य एकवचने अचोस्कुन्दम्, अचोस्कुन्दुव, अचोस्कुन्दुम। सम्यक्। विधिलिङि तत्र एवं प्रथमपुरुषे चोस्कुन्द्यात्, चोस्कुन्द्यात्तां, चोस्कुन्द्युः, मध्यमपुरुषे चोस्कुन्द्याः, चोस्कुन्द्यातं, चोस्कुन्द्यात, उत्तमपुरुषे चोस्कुन्द्यां, चोस्कुन्द्याव, चोस्कुन्द्याम। आश्रिलिङि चोस्कुन्द्यात्, चोस्कुन्द्यास्तां, चोस्कुन्द्यासुः, चोस्कुन्द्याः, चोस्कुन्द्यास्तं, चोस्कुन्द्यास्ता, चोस्कुन्द्यासं, चोस्कुन्द्यास्व, चोस्कुन्द्यास्म। लुङि अचोस्कुन्दीत्, अचोस्कुन्दिष्टाम्, अचोस्कुन्दिषुः, अचोस्कुन्दीः, अचोस्कुन्दिष्टम्, अचोस्कुन्दिष्ट, अचोस्कुन्दिषम्, अचोस्कुन्दिष्व, अचोस्कुन्दिष्म। लृङि
अचोस्कुन्दिष्यत् अचोस्कुन्दिष्यताम् अचोस्कुन्दिष्यन् अचोस्कुन्दिष्यः अचोस्कुन्दिष्यतम् अचोस्कुन्दिष्यत अचोस्कुन्दिष्यम् अचोस्कुन्दिष्याव अचोस्कुन्दिष्याम। समीचीनम्। व्याख्याता लुङि उक्तवान् खलु किं लुङि तु अस्ति जो प्रत्येति नित्यमीट् अचोस्कुन्दीत् अचोस्कुन्दिष्ठाम् इत्यादि अस्तु उक्तान्येव। अग्रे लेखनदोषः ईषज्जातः अस्ति मम व्याख्याग्रन्थे मामुदीत् इति जातमस्ति भवन्तः तत्र ओकारं योजयन्तु मोमुदीत् इति। तत्र मूले कथ्यते मोमुदीति अग्रे मुदहर्षे इति धातुः पूर्वं पठितः खलु गुहादौ तत्र कथ्यते मुदहर्षे इति नाभ्यस्तस्याच् सार्वधातुः इति लघुपदगुणो न लघुपदगुणः प्राप्तः परन्तु नाभ्यस्तस्याच् सार्वधातुः इत्यनेन लघुपदगुणनिषेधः क्रियते इति भावः। कथयति अग्रे मोमोत्तीति कथयति ईडभावे अचपरकत्वाभावात् नाभ्यस्तस्याच् सार्वधातुः इति लघुपदगुणो निषेधो न अर्थात् लघुपदगुणः प्रवर्तते एव इति अतः मोमोत्ति इत्यपि रूपं भवति इति भावः। द्विवचने मोमुत्तः बहुवचने मोमुदति उत्तमपुरुषस्य मध्यमपुरुषे मोमुदीषि मोमोत्सीति एकवचने रूपद्वयं मोमुत्थः मोमुत्थ इति द्विवचनबहुवचनयोः उत्तमपुरुषे मोमुदीमि मोमुद्मि इति एकवचने मोमुद्वः मोमुद्मः इति द्विवचनबहुवचनयोः रूपे भवतः। लिटः रूपं मूले प्रदत्तं वर्तते मोमोदाञ्चकार अत्र गुणः भविष्यति नाभ्यस्तस्याच् सार्वधातुः इति निषेधः नैव प्रवर्त्स्यति इति भावः। तर्हि तत्र लिटि वदामः मोमोदाञ्चकार मोमोदाञ्चक्रतुः मोमोदाञ्चक्रुः मोमोदाञ्चकर्थ मोमोदाञ्चक्रतुः मोमोदाञ्चक्र मोमोदाञ्चकार मोमोदाञ्चकर मोमोदाञ्चकृ मोमोदाञ्चकृम बहुलिटि मोमोदाम्बभुव मोमोदाम्बभुवतुः मोमोदाम्बभुवुः मोमोदाम्बभूविध मोमोदाम्बभुवतुः मोमोदाम्बभुव मोमोदाम्बभुव मोमोदाम्बभूविव मोमोदाम्बभूविम असिलिटि मोमोदामास मोमोदामासतुः मोमोदामासुः मोमोदामासिथ मोमोदामासथुः मोमोदामास मोमोदामास मोमोदामासिव मोमोदामासिम लुटि लुटि मूले उक्तमस्ति खलु मोमोदिता व्याख्याता कथयति न धातुर्वार्धातुके इति गुणनिषेधस्तु न धात्वंशलोपनिमित्ते आर्धातुके परे एव तन्निषेधस्य प्रवृत्तेः इह च यङ्लुकः अनैमित्तिकत्वस्य उक्तत्वात् एवं खलु तत्र न धातुलोप आर्धधातुके इति सूत्रमस्माभिः अत्रैव प्रकरणे अग्रे पठनीयमस्ति क्वचित् इति सत्यम् अत्रैव अग्रे पठिष्यते तत्रापि तुर्वीहिंसायाम् इति पठनसन्दर्भे पठिष्यते सामान्यः परिचयः तस्य सूत्रस्य अस्ति चेत् एषा पङ्क्तिः अवगम्यते एवं खलु इति लुटि अपि रूपाणि सम्पन्नानि मोमोदिता मोमोदिता मोमोदितारो मोमोदितारः मोमोदितासि मोमोदितास्थः मोमोदितास्थ मोमोदितास्मि मोमोदितास्वः मोमोदितास्मः लृटि वदामः मोमोदिष्यति मोमोदिष्यतः मोमोदिष्यन्ति मोमोदिष्यसि मोमोदिष्यथः मोमोदिष्यथ मोमोदिष्यामि मोमोदिष्यावः मोमोदिष्यामः लोटि मोमोदीतु मोमोत्तु मोमुत्तात् एवं खलु इति त्रीणि रूपाणि एकवचने ततः द्विवचने मोमुत्तां बहुवचने मोमोदतु मध्यमपुरुषे मोमुद्धि मोमुत्तात् मोमुत्तं मोमुत्ता मोमुदानि मोमुदाव मोमुदाम इति तत्र लोटि लङि तत्र मूले तावत् अमोमुदीत् इति एकं रूपं दत्तमस्ति खलु ईटः पक्षे ईडभावपक्षे अमोमोत्
द्विवचने अमोमुत्तां, बहुवचने अमोमुदुः इति दत्तमस्ति। मध्यमपुरुषस्यापि दत्तमस्ति अमोमुदीः अमोमोः। नाम अमोमुदीः इति तत्र रूपम् ईटः पक्षे सिपि खलु। ईडभावपक्षे अमोमोत्, परन्तु अमोमोः इति रूपं क्वथ्यम्। अमोमुदीः इति यद्रूपं प्रदत्तं वर्तते तदा आम्, तत्र ईटः पक्षे मध्यमपुरुषे एव अस्ति खलु, वा न वा? तर्हि पक्षे अमोमोः इति कथं? सत्यं, सिपः स भवति खलु, तस्य ऋत्वं विसर्गादिकञ्च भवति खलु। अमोमो सिप् नैव, धातुः कः अस्ति? मुद् इति अस्ति खलु। यङ् नुङन्तः धातुः कः सम्पद्यते? मो मुद् इति। तत्र सत्सु निमित्तेषु गुणः भवति, अन्यथा न अभ्यस्तस्याच् विसारधातुः इत्यनेन निषेधो भवति। तत्र लङः एकवचने, प्रथमपुरुषस्य एकवचने ईडभावपक्षे तु अमो मुद् ति गुणः भवति। अमोमोद् ति इतश्च इकारलोपो अमोमोत् इति सिद्ध्यति। मध्यमपुरुषे तावत् अमो अमो मुद् ति इति अस्ति खलु, तत्र तकारः यः अस्ति तस्य तकारस्य संयोगान्तलोपः तकारः। तर्हि धातोः यः तकारः वर्तते तस्यैव विकल्पचर्थद्वारा अमोमोत् इति सिद्ध्यति, एवं खलु। यतोहि अमोमुद् इति खलु अस्ति अत्र धातुः, तस्य गुणः भवति। अस्तु, इदानीं मध्यमपुरुषे आगच्छामः एकवचने। अमोमोः इति दृश्यते खलु मूले, त्रैरूप्यं दृश्यते। अमोमुदीः, अमोमोः, अमोमोत् इति। दश्च, यस्, यथा पूर्वं त्रैरूप्यं मध्यमपुरुषे दृष्टं खलु, तद्वत् वदामि, पश्यन्तु। अमोमुद् सिप् नाभ्यस्तस्य, नाम अत्र गुणः भवति। अमोमोद् सिप्, सिपः स्, दकारस्य ऋत्वम्। अमोमो सिपि धातोः रुर्वा, सिपि परतः एव एषा व्यवस्था, एवं खलु। अमोमो ऋ स्, हल्ङ्यादेन सिपः लुक्, सस्य ऋत्वे विसर्गति, अमोमोः। सम्यक्। अमोमोत् इत्यत्र तु दस्य ऋत्वं न भवति। अमोमोद् स् इत्यवस्थायां सिपः लुक् विकल्पचर्थद्वारा अमोमोत् अमोमोद् इति रूपद्वयम् अत्रापि लभ्यते। यद्यपि मूले रूपत्रयम् अस्ति, वावसाने इति विषयं पुरस्कृत्य तत्रत्य विकल्पयुक्तं रूपम् अत्र न दत्तम् अस्ति, पूर्वमपि न दत्तं, तदस्माभिः स्वयमेव अवगन्तव्यं। समीचीनम्। इति लङि मध्यमपुरुषस्य एकवचने भवति। द्विवचने आम्, तत्र अमोमुत्तम्, अमोमुत्ता। उत्तमपुरुषे अमोमुदम्, अमोमुद्व, अमोमुद्म। सम्यक्। अमोमुदम् एवम् अच्परकत्वं भवति। अमोमुद्व, तत्र किमुक्तं? नाभ्यस्तस्याचि पीति सार्वधातुके, पीति परतः एव सः विषयः अस्ति, अतः अत्र तु नाम गुणः न भवत्येव, वसि मसि च परतः। अमोमुद्व अमोमुद्म इति। सम्यक्। व्याख्यात्रा लुङि एव विशेषः अग्रे उच्यमानः वर्तते, मूले अपि। वयं तु इतः पूर्वम् अन्येषु लकारेषु अपि रूपाणि वदामः। विधिलिङ्ग् अग्रे भवति तस्य। मोमुद्यात्, मोमुद्यातां, मोमुद्युः, मोमुद्याः, मोमुद्यातं, मोमुद्याता, मोमुद्यां, मोमुद्याव, मोमुद्याम, इमानि रूपाणि भवन्ति। आशीर्लिङ्गि
मोमुद्यात् मोमुद्यास्तां मोमुद्यासुः, मोमुद्याः मोमुद्यास्तं मोमुद्यास्त मोमुद्यासं मोमुद्यास्व मोमुद्यास्म। लुङि कथयति। अमोमोदीत् इत्यस्ति मूले कथयति व्याख्यातः लुङि गुणः इति कथयति। सिज्निमित्तक इति शेषः केन पुगन्तलघुपदस्य च इति। तेन वा अथवा नैव नाभ्यस्तस्याचिपिति सार्वधातुके इत्यनेन लघुपदगुणः निषिध्यते। अत्र सार्वधातुकविषयः नास्ति, अतः पुगन्तलघुपदस्य च एवमेव तेनैव गुणः। तदेव कथयति। अतो नाभ्यस्तस्याचि इति गुणनिषेधः न शङ्क्यः। नाभ्यस्तस्याचि पिति सार्वधातु इति उच्यते खलु। अस्तु, सार्वधातुकत्वं तु परतः अस्ति एव। सम्यक् सम्यक्। सिज्निमित्तकः गुणः अस्ति अत्र। सिचं निमित्तीकृत्य तु पुगन्तलघुपदस्य इति प्रवर्तते एव खलु इति भावः। अस्तु, आशीर्णिः अमोमोदिष्यत् अमोमोदिष्यताम् अमोमोदिष्यन् अमोमोदिष्यः अमोमोदिष्यतम् अमोमोदिष्यत अमोमोदिष्यम् अमोमोदिष्याव अमोमोदिष्याम इति इमानि अत्र भवन्ति रूपाणि। अग्रे कूर्दक्रीडायाम् इति धातुः स्वीक्रियमाणः वर्तते। पुनः पुनः अतिशयेन वा कूर्दते, कूर्दनं करोति इत्येतस्मिन् अर्थे तत्र तस्य धातोः यङ्लुगन्तव्यवस्था उच्यमाना वर्तते। कथयति चोकूर्ति इति कथयति। कूर्दक्रीडायां यङ्लुगद्वित्वादि ईडभावे उपधायाञ्च इति दीर्घः। उपधायाञ्च इत्यनेन दीर्घो भवति। अतः किं चोकूर्ति, वस्तुतः धातुः तु कुर्द इत्येव, अतः दीर्घे सति चोकूर्ति इति लभ्यते। चोकूर्दीति इति ईटः पक्षे तत्र रूपं वर्तते। अस्तु, चोकूर्दीति इति अत्र तथा क्रमः भिन्नतया आश्रितः। पूर्वं सर्वत्र ईड् पक्षे यद्रूपं भवति, ईट् पक्षे यद्रूपं भवति तदादौ कथयति, ईडभावपक्षे यद्रूपं तदनन्तरं कथयति। अत्र मूले ईडभावपक्षे रूपं यद् भवति तदादौ दृश्यमानं वर्तते, ईटः पक्षे तु यद्रूपं वर्तते तत् पश्चात् दृश्यमानं वर्तते। भवतु तत्र मूले तु तावत् लङः एव चर्चा साक्षात् अग्रे क्रियमाणा वर्तते। वयम् इतः प्राक्तनेषु लकारेषु अपि रूपाणि वदामः। लटि द्विवचने चोकूर्तः, बहुवचने चोकूर्दति, मध्यमपुरुषे चोकूर्दिशि चोकूर्त्सि इति एकवचने रूपद्वयं, द्विवचने चोकूर्थः, बहुवचने चोकूर्थ, उत्तमपुरुषे चोकूर्दीमि चोकूर्द्मि इति रूपद्वयं नाम उत्तम एकवचने, द्विवचने चोकूर्द्वः, बहुवचने चोकूर्द्मः। ततः लिटि चोकूर्दाञ्चकार चोकूर्दाञ्चक्रतुः चोकूर्दाञ्चक्रुः चोकूर्दाञ्चकर्थ चोकूर्दाञ्चक्रतुः चोकूर्दाञ्चकार चक्र चोकूर्दाञ्चकार चोकूर्दाञ्चक्र चोकूर्दाञ्चकृव चोकूर्दाञ्चकृम भुविलिटि। चोकूर्दां बभूव चोकूर्दां बभूवतुः चोकूर्दां बभूवुः चोकूर्दां बभूविथ चोकूर्दां बभूवथुः चोकूर्दां बभूव चोकूर्दां बभूव चोकूर्दां बभूविव चोकूर्दां बभूविम असिलिटि। चोकूर्दामासा चोकूर्दामासतुः चोकूर्दामासुः चोकूर्दामासिथ चोकूर्दामासथुः चोकूर्दामासा चोकूर्दामासा चोकूर्दामासिव चोकूर्दामासिम लुटि। चोकूर्दिता चोकूर्दितारौ चोकूर्दितारः चोकूर्दितासि चोकूर्दिता एवं चोकूर्दितासि चोकूर्दितास्थः चोकूर्दितास्थ चोकूर्दितास्मि चोकूर्दितास्वः चोकूर्दितास्मः। सम्यक्। ततः लृट् लकारः भवति। चोकूर्दिष्यति चोकूर्दिष्यतः चोकूर्दिष्यन्ति चोकूर्दिष्यसि चोकूर्दिष्यथः चोकूर्दिष्यथ चोकूर्दिष्यामि चोकूर्दिष्यावः चोकूर्दिष्यामः लोटि। चोकूर्दीतु चोकूर्तु चोकूर्तात् इति एकवचने त्रीणि रूपाणि प्रथमपुरुषे, द्विवचने चोकूर्तां चोकूर्दतु इति बहुवचने च, मध्यमपुरुषे चोकूर्धि चोकूर्तात् इति एकवचने, द्विवचने चोकूर्तं बहुवचने चोकूर्त, उत्तमपुरुषे चोकूर्दानि चोकूर्दाव चोकूर्दाम इति इमानि रूपाणि भवन्ति। लङि यानि रूपाणि भवन्ति तानि रूपाणि तु वयम् अग्रिमे पाठे पठिष्यामः। मूलेपि तत्र
विशेषेण उच्यमानं वर्तते, व्याख्यात्रा तु उच्यमानम् अस्ति एव। अद्यतनपाठः अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरितिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च यङ्लुक्प्रकरणस्यास्य अस्माकं क्रमे एषः चतुर्थः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।